इदानीं भारतार्थविनिर्णयः श्रीमद्भागवतग्रन्थः इति विषयम् आधारीकृत्य स्वमतं प्रकटयितुम् आहूयन्ते राष्ट्रीयसंस्कृतविश्वविद्यालयस्य वरिष्ठाध्यापकाः नारायणमहोदयाः। एते इदानीं तिरुपतौ संस्कृतविश्वविद्यालयस्य द्वैतविभागस्य अध्यक्षपदम् अलङ्कुर्वन्तः सन्ति। नव्यन्यायशास्त्रे अपि इमे विद्वांसः पारङ्गताः। नैके विद्वांसः एतेषां मार्गदर्शनं प्राप्य स्वशोधप्रबन्धं रचयामासुः। एवम् एतादृशाः भारतीयशास्त्रपरम्परायाः आधारभूताः विद्वांसः सभाम् अलङ्कुर्वन्तः सन्ति। अधुना तेषां वाक्स्रजैः सज्जा भवतु इयं सभा इति प्रार्थये। श्री गुरुभ्यो नमः। हरि ओम। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। श्रीमल्लक्ष्मीनृसिंहस्य श्रियं दिशतु मे नखः स्वभक्ताभीष्टदानाय समुपात्तदशाकृतेः। आचार्यः पवनोऽस्माकम् आचार्याणी च भारती देवो नारायणश्रीशः देवी मङ्गलदेवता। पंचदश निमेषेषु यथाशक्ति मम अभिप्रायं प्रकटितुम् अहम् अत्र उपस्थितोऽस्मि। अत्र ये भक्ताः समुपस्थिताः सन्ति तान् सर्वानपि यथायोग्यम् अभिवन्द्य एवं पुराणतिलकस्य निर्मातारः ये सन्ति तान् सर्वानपि अभिवन्द्य मम विषयमहं साक्षात् प्रस्तोतुम् इच्छामि। यद्यपि संस्कृतभाषया उच्यते सरलभाषा भवति, चिन्ता मास्तु। विषयः अस्ति भारतार्थविनिर्णयः इति श्लोके अस्ति, परन्तु गीतार्थनिर्णयः कथं भवति इति विषयः प्रदत्तः अस्ति आह्वानपत्रिकायां। तदनुगुणमेव अहं वक्तुम् इच्छामि। भारतार्थविनिर्णयः इत्यपि अस्ति, यतोहि भगवद्गीता नाम महाभारतपारिजातमधुभूता। भगवद्गीता महाभारतं नाम पारिजातपुष्पं भवति। पारिजातपुष्पस्य मधु मकरन्दः भवति भगवद्गीता। अतः भगवद्गीता नाम महाभारतस्य सारभूतः। तदर्थं भगवद्गीतायाः अर्थनिर्णयः क्रियते चेत् अलं महाभारतस्य अर्थनिर्णयः जात एव इति वक्तुं शक्नुमः। तदर्थं प्रायः आयोजकैः तथैव विषयः प्रदत्तः इति अहं भावयामि। यद्यपि यः अयम् अद्य चर्चायाः कृते स्वीकृतः श्लोकः अस्ति, अर्थोऽयं ब्रह्मसूत्राणां भारतार्थविनिर्णयः गायत्री भाष्यरूपोऽसौ वेदार्थपरिबृंहितः पुराणानां साररूपः साक्षात् भगवतोदितः। अंडरलाइन कर्तव्यं। साक्षात् भगवतोदितः 12 स्कन्धसंयुक्तः शतविच्छेदसंयुतः ग्रन्थोऽष्टादशसाहस्रः श्रीमद्भागवताभिधः इति अस्ति। अयं श्लोकः मध्वाचार्यैः भागवततात्पर्ये प्रथमश्लोकस्य व्याख्याने प्रप्रथमम् उल्लिखितः।
गरुडपुराणान्तर्गतः अयं श्लोकः इति मध्वाचार्यैः अयम् उल्लिखितः भागवतस्य माहात्म्यसूचनार्थम्। मध्वाचार्यैः बहुषु ग्रन्थेषु अयं क्रमः अनुसृतः। तन्त्रसारसङ्ग्रहेऽपि ओङ्कारात् कथं समेषां शास्त्राणां विस्तारः भवति इति तन्त्रसारसङ्ग्रहे अस्ति। एवमेव अनुव्याख्यानेऽपि आचार्याः मध्वाचार्याः अनुव्याख्यानेऽपि ओङ्कारः, अनन्तरं व्याहृतिः, तदनन्तरं गायत्री, तदनन्तरं पुरुषसूक्तं, पुरुषसूक्तस्य त्रिवर्गस्य व्याख्यानमेव वेदत्रयम् इति, तदनन्तरं तेषां निर्णयः सर्वत्र कृतः, समेषां शास्त्राणां प्रवृत्तिः इति। एतस्य परिकल्पनस्य मूलं तत्सर्वमेव। नाम बहुत्र मध्वाचार्यैः अनेक प्रमाण पुष्टितः विचारः संस्थापितः। ओङ्कारादेव सर्वाणि शास्त्राणि विस्तीर्णानि। ओङ्कारस्य व्याख्यानभूतं भवति भूता भवति व्याहृतिः, व्याहृतेः अर्थः भवति पादत्रयात्मिका गायत्री, गायत्र्याः विस्तारः भवति पुरुषसूक्तं, त्रिवर्गात्मकस्य पुरुषसूक्तस्य विस्तारः भवति वेदत्रयम् इति। वेदानां निर्णयार्थं ब्रह्मसूत्राणि, अनन्तरं ब्रह्मसूत्राणि भगवता वेदव्यासेन विहितानि निर्मितानि। तत्र ये अनधिकारिणः, तत्तु श्रील जीवगोस्वामिभिः तथा गोविन्दभाष्येपि बहुत्र उल्लिखितं विद्यते तद्वचनं। स्त्रीशूद्रब्रह्मबन्धूनां त्रयीन श्रुतिगोचरा इत्यादि विषयम् आश्रित्य तर्हि तेषामपि मोक्षसाधनार्थं महाभारतं चकार। तर्हि महाभारतं पञ्चमवेदः इति उच्यते। इतिहासपुराणः पञ्चमो वेदानां वेदः इति तद्वचनात्, नाम वेदव्यासवचनात् इति अर्थः मध्वाचार्याः वदन्ति। तर्हि भगवता वेदव्यासेनैव स्पष्टम् उक्तं महाभारतं हि पञ्चमवेदत्वेन परिगण्यते। भवद्भिः एतदपि श्रुतं स्यात्, महाभारतं तथा सर्वाणि शास्त्राणि एकदा तुलायाम् आरोपिताः आसन्, तदा अत्यरिच्यत भारतं, महत्वात् भारवत्वाच्च महाभारतमुच्यते। तर्हि सर्वाणि शास्त्राणि एकत्र, महाभारतम् एकत्र तुलायाम् आरोपिताः, तदा महाभारतस्य महत्वात् तदेव अत्यरिच्यत, नाम उपरि न गतम्, अधः अत्यरिच्यत इत्यस्य अधः गतं। तत् यत्र भारः अधिकः भवति तत् अधः गच्छति। एवं महाभारतम् अत्यन्तं विशिष्टं भवति। तादृशस्य महाभारतस्यापि निर्णयः क्रियते भागवतेन इति। यद्यपि भागवतस्य आविष्करणसन्दर्भे यदा व्यासः चिन्ताग्रस्तः आसीत् महाभारतं विरचय्यापि, महाभारतरचनानन्तरम् अपि व्यासः दुःखितः आसीत्। तदा नारदमुनिः आगच्छति, पृच्छति किमर्थं दुःखितः इव दृश्यते इति। तदा एतत् सर्वं कृतं तथापि मम मनसि तुष्टिः नास्ति इति भगवता वेदव्यासेन उक्तं। तदा तत्र यः वार्ता सञ्जाता द्वयोर्मध्ये, तत्र स्पष्टं ज्ञायते यद्यपि महाभारतं समस्तशास्त्रनिर्णयात्मकं भवति सत्यं, तत्र यथा भगवतः प्रतिपादनं विद्यते तद्वत् अन्यत्र कुत्रापि नास्ति, तदपि सत्यम् अङ्गीकुर्मः। परन्तु तथापि व्यासमनसि तुष्टिः नास्ति, तृप्तिः नास्ति। किमर्थम् इत्युक्ते तत्र अधिकारिणः अनेकप्रकारकाः भवन्ति। तत्तु जीवगोस्वामिभिः अनन्तरं गोविन्दभाष्यकारैः सर्वत्रापि निरूपितमस्ति।
अधिकारिणः अनेकप्रकारकाः भवन्ति, मन्दाः, मध्यमाः, उत्तमाः इति। उत्तमाधिकारिणां महाभारते यत् प्रतिपादितं भगवत्स्वरूपं तद् ग्रहीतुं शक्यते, परन्तु ये मन्दाधिकारिणः सन्ति ते तु क्लेशमनुभवन्ति, कष्टमनुभवन्ति। कुतः इत्युक्ते महाभारते भगवतः स्वरूपनिर्णयः कृतः, भगवतः महिमानं निरूपितवन्तः, तथापि तत्र मध्ये अनेकविधाः कथाः मिश्रिताः सन्ति। यावत् भगवन्निरूपणं विद्यते तदपेक्षया कथा एव अधिका विद्यते। तत्र कर्णः आगच्छति, दुर्योधनः आगच्छति, अनेके विचाराः, न केवलं पाण्डवकौरवानां कथा, उपकथाः अपि भवन्ति तत्र, अनेकविधकथाः। अतः लौकिकाः किं कुर्वन्ति इत्युक्ते तादृशविषयेषु एव आसक्ताः, भगवति अनासक्ताः भवन्ति। तदर्थं केवलं यथा भगवती एव आसक्ताः मन्दाः अपि स्युः, तादृशग्रन्थः कश्चन निर्मेयः इति चिन्तितः आसीत्। तदर्थं समाधिनानुस्मरयद्विचेष्टितम्। समाधिना अनुस्मरः इत्यस्य अर्थः कः? तत्र पुराणानां विषये प्रसिद्धः कश्चन श्लोकः विद्यते। भाषात्रयं न जानाति रीतीनां शतमेव च पुराणार्थं वदन् याति नरकं। पुराणार्थं वदन् नरकं याति नात्र संशयः। तर्हि काः ताः भाषाः? समाधिभाषा अत्र आगता, इतोपि दर्शनभाषा, गुह्यभाषा, नाम ग्रन्थानां तदानीन्तनकाले निर्मिति सन्दर्भे एते नियमाः, कोडिङ्ग् सिस्टम् यथा भवति अद्य कंप्यूटर् मध्ये, तद्वदेव तदानीन्तनकाले ग्रन्थनिर्माणक्रमे यथा भवन्तः शृण्वन्ति गौडीरीतिः, पाञ्चालीरीतिः। अद्यैव पश्यन्तु, हिन्दीभाषायां कति प्रकाराः सन्ति। एकैकत्र उत्तरदेशे एव वयं गच्छामश्चेत् हिन्दीभाषा भिन्ना भिन्ना भवति। तद्वत् रीतयः भवन्ति भाषायां। तर्हि काः ताः रीतयः, काः ताः भाषाः इति अज्ञात्वा यदि पुराणार्थं वदति, यतोहि पुराणे एकत्र किम् आगच्छति, कापि कथा, अर्जुनः 100 कौरवान् मारितवान् इति एकत्र आगच्छति, अन्यत्र भीमः इति आगच्छति। अरे व्यासः किं सम्यक् अस्ति वा न वा? एकत्र एकं वदति, अन्यत्र अन्यद् वदति, परस्परं विरोधः अस्ति खलु। एतादृशविरोधानां परिहारार्थमेव मध्वाचार्यैः महाभारततात्पर्यनिर्णयः, भागवततात्पर्यम् इति ग्रन्थद्वयं दत्तं। यदि वयं पश्यामः अवश्यम् आश्चर्यम् अनुभवामः। सत्यं खलु, महाभारते एते विरोधाः सन्ति खलु इति भाति। भारतभागवतयोः अपि विरोधः अस्ति बहुत्र, मध्वाचार्यैः प्रदर्शितः। अतः अस्माभिः अवश्यम् एतादृशविषये मनः देयं भवति। तर्हि भागवते ईदृशसन्दर्भः नास्ति। भागवतं नाम समाधिनानुस्मर यदस्ति तदेव वदति। तत्रापि क्वचित् क्लेशः स्यात्, परन्तु यावान् क्लेशः महाभारते, वेदेषु, इतरपुराणेषु विद्यते, सः क्लेशः भागवते नास्ति। यतोहि भागवतं हि भक्तिप्रधानं, भक्त्यैव भगवान् तुष्टिं प्राप्नोति, न अन्येन केनचित्। यदि भक्तिः नास्ति भगवति, ज्ञानमपि व्यर्थं, कर्म अपि व्यर्थं। भवन्तः निष्कामकर्म कुर्वन्ति वा, सकल वस्तुविषयकज्ञानं प्राप्नुवन्ति वा, भगवति भक्तिः अस्ति वा न वा? तत् वीसा इवत् भवति। वीसा अस्ति चेत् प्रवेशः, नो चेत् नास्त्येव। यत्किमपि धनं कियद्वा भवतु भवतः सविधे, तद्वत् भगवति भक्तिः कर्तव्या। भक्तिं विना किमपि न भवति। तादृशी भक्तिः कथं जायते इत्युक्ते भागवतेनैव, न अन्येन केनचित्। एवं तदर्थं
अयं सारः मया उक्तः यद्यपि श्रीलजीवगोस्वामिभिः तत्त्वसन्दर्भे तावत् विशेषतया एतस्मिन् विषये श्लोकः यः अस्ति अर्थोऽयं ब्रह्मसूत्राणां तत्रापि विशेषतः गायत्री भाष्यरूपोऽसौ इत्यस्मिन् विषये अधिकः विचारः कृतः तैः जीवगोस्वामिभिः गायत्री भाष्यरूपोऽसौ इत्यस्मिन् विषये यतोहि गायत्र्याः अर्थः पुराणेन कथं भवति भोः मन्त्रः भवति तत्र विशिष्टविषयाः भवन्ति इत्युक्ते मध्वाचार्यैः एकेनैव श्लोकेन तत् निरूपितमस्ति ओम् अशेषगुणाधारः ओम् इत्युक्ते अशेषगुणाधारः अनन्तरं पूर्णः भूतिवरः अनन्तसुखः भूः भुवः स्वः सुखो यत् व्याहृतीरितः गुणैः ततः तत्सवितुर्वरेण्यम् इत्यत्र तत् इति अस्ति खलु ततः व्याप्तः गुणैः ततः गुणैस्ततः प्रसविता सृष्टिकर्ता प्रसविता सृष्टिकर्ता गुणैस्ततः प्रसविता वरणीयः वरेण्यं वरणीयः सर्वैः अपि वरणीयः स्वीकर्तव्यः भजनीयः प्रार्थनीयः अतः गुणैस्ततः प्रसविता वरणीयो गुणोन्नतेः किमर्थं वरणीयः इत्युक्ते भवतां कृते किम् अपेक्षते लोकः सर्वः अपि किम् इच्छति सुखम् इच्छति सुखस्य ब्याङ्क् भवति भगवान् ब्याङ्क्तः एव खलु धनं स्वीकर्तुं शक्नुमः अतः सुखमेव सुखस्य राशिः सुखस्य अल्टिमेट् सः इन्फिनिट् सुखं भगवान् भवति अतः ततः एव सुखं स्वीकर्तव्यम् अन्यः कः दातुं शक्नोति अतः सः वरणीयः गुणोन्नतेः भर्गः इति अस्ति खलु भ ऋ ग भ इत्युक्ते ज्ञानं र इत्युक्ते रतिः क्रीडा नाम क्रिया भवति अनन्तरं ग इत्युक्ते ज्ञानम् एवं भ ऋ ग इति भर्गः देवस्य धीमहि धियो यो न प्रचोदयात् इति सरलरीत्या एतदेव भागवते निरूपितमस्ति इति वक्तुं वयं शक्नुमः एवं भगवद्गीतायाः अर्थनिर्णयः कथं भवति इति एकं वा द्वयं वा उदाहरणं दत्वा अहं विरमामि यतोहि समयः समाप्यते भवन्तः जानन्ति भगवद्गीतायां निष्कामकर्मणः प्राधान्यं विद्यते नैष्कर्म्यं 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 नाम किं किं कर्मपरित्यागो वा बहुभिः तथा व्याख्यातं परन्तु ज्ञानिनामपि कर्म विहितं ज्ञानिभिरपि कर्म अवश्यं कर्तव्यम् इति बहुत्र अस्माभिः द्रष्टुं शक्यते ईशावास्योपनिषदि अपि कुर्वन्नेवेह कर्माणि जिजीविषेक्षतगुं समाः एवं त्वयि कर्म न अन्यथा इतः न लिप्यते नरैः इत्यादिकं तत्र विद्यते तर्हि कुर्वन्नेव इह कर्माणि एवकारः तत्र विद्यते अतः ज्ञानी वा भवतु यः कोऽपि वा भवतु कर्म अवश्यं कर्तव्यं कर्म कर्तव्यम् इत्युक्ते कर्म अकृत्वा स्थातुं कोऽपि न शक्नोति यतः चेतनः खलु चेतनस्य स्वभावः कः चेतनस्य स्वभावः भवति ज्ञानम् आनन्दः क्रिया तर्हि क्रियां विना न हि कश्चित् क्षणमपि जातु तिष्ठति अकर्मकृत् अतः कर्म अवश्यं करोत्येव परन्तु किं कर्म कर्तव्यं किं न कर्तव्यं किं विरुद्धं कर्म इति ज्ञानिनः मोहिताः ज्ञानिनः अपि मोहिताः भवन्ति इति तदर्थमेव भगवद्गीतायामपि अस्ति अन्यत्रापि अस्ति तत्र कः निर्णयः दत्तः इत्युक्ते तत्र भागवतवचनं भवति कर्मभिः शुद्धसत्त्वस्य वैराग्यं जायते हृदि कर्मभिः शुद्धसत्त्वस्य वैराग्यं जायते हृदि तदनन्तरं वैराग्यसम्पादनानन्तरमपि यः भजनादिकर्म श्रवणादिकर्म करोति सः भक्त्यतिशयं प्राप्नोति भक्त्यतिशयेनैव अपरोक्षज्ञानिनः अपि भक्त्यतिशयेनैव मोक्षप्राप्तिः नाम स्वरूपानन्द आविर्भावः मोक्षः इति अस्माकं सिद्धान्तः यः कोऽपि वा सिद्धान्तः भवतु मोक्षः आवश्यकश्चेत् मुक्तिः आवश्यका चेत् अपरोक्षज्ञानानन्तरं भक्त्यतिशयः अपेक्षते दृढा भक्तिः अपेक्षते इति
ಭಾಗವತವಚನಂ ಸ್ಪಷ್ಟಂ ನಿರೂಪಯತಿ. ತದೇವ ನ ತಸ್ಯ ತತ್ವಗ್ರಹಣಾಯ ಸಾಕ್ಷಾತ್ ವರೀಯಸೀರಪಿ ವಾಚಃ ಸಮಾಸನ್ ಸ್ವಪ್ನೆ ನಿರುಕ್ತ್ಯ ಗೃಹಮೇಧಿ ಸೌಖ್ಯಂ ನ ಯಸ್ಯ ಹೇಯಾನುಮಿತಂ ಸ್ವಯಂ ಸ್ಯಾತ್. ನಾಮ ಶಾಸ್ತ್ರವಿಹಿತ ಕರ್ಮ ಏವ ಕರ್ತವ್ಯಂ. ಶಾಸ್ತ್ರೇ ವಿಹಿತಂ ಖಲು ಕಿಂ ಸ್ವರ್ಗಕಾಮೋ ಯಜೇತ, ಪುತ್ರಕಾಮಃ ಪುತ್ರೇಷ್ಟ್ಯಾ ಯಜೇತ ಇತ್ಯಾದಿ ರೀತ್ಯಾ ಶಾಸ್ತ್ರೇ ಫಲಮಪಿ ಕಾಮನೀಯಂ ಉಕ್ತಮಸ್ತಿ. ತರ್ಹಿ ಫಲಕಾಮನಯಾ ಯದಿ ಕರ್ಮ ಕರೋತಿ ತರ್ಹಿ ಬಂಧಕಮೇವ ಭವತಿ. ಅತಃ ಕರ್ಮತ್ಯಾಗಃ ಕರ್ತವ್ಯಃ ಇತಿ ಅಸ್ಮಾಭಿರುಚ್ಯತೆ ಇತಿ ಚೇತ್ ನ ತಥಾ. ತದರ್ಥಂ ಭಾಗವತಂ ವದತಿ ಕಿಮಿತಿ ರೋಚನಾರ್ಥಂ ಫಲಶ್ರುತಿಃ. ಕರ್ಮಾಕರ್ಮ ವಿಕರ್ಮೇತಿ ವೇದವಾದಃ ನ ಲೌಕಿಕಃ ವೇದಸ್ಯ ಚ ಈಶ್ವರತ್ವಾತ್ ತತ್ರ ಮುಹ್ಯಂತಿ ಸೂರಯಃ ಇತಿ ಸ್ಪಷ್ಟತೆಯ ಭಾಗವತೆ ಏಕಾದಶಸ್ಕಂದೆ ರೋಚನಾರ್ಥಂ ಫಲಶ್ರುತಿಃ ಇತಿ ವಚನಂ ಸ್ಪಷ್ಟತೆಯ ತತ್ರ ವಿದ್ಯತೆ. ಏವಂ ರೋಚನಾರ್ಥಂ ಫಲಶ್ರುತಿಃ ಇತ್ಯಸ್ಯ ಅರ್ಥಃ ಕಃ? ಯಥಾ ಮಾತಾ ರುಗ್ಣಸ್ಯ ಪುತ್ರಸ್ಯ ಕೃತೆ ಔಷಧಂ ದದಾತಿ. ಔಷಧಂ ಪುತ್ರಃ ನ ಸ್ವೀಕರೋತಿ, ಯತೋಹಿ ತತ್ ಅತ್ಯಂತಂ ತಿಕ್ತಂ ಭವತಿ. ಬಿಟರ್ ಇತಿ ತಿಕ್ತಂ ಭವತಿ. ತರ್ಹಿ ತಿಕ್ತಂ ಔಷಧಂ ಪುತ್ರಃ ನ ಸ್ವೀಕರೋತಿ ಇತಿ ಕೃತ್ವಾ ಆದೌ ಮಾತಾ ಕಿಂ ಕರೋತಿ? ಮುಖೆ ಶರ್ಕರಾಂ ಸ್ಥಾಪಯತಿ. ಶುಗರ್ ಶರ್ಕರಾಂ ಸ್ಥಾಪಯತಿ. ಯದಾ ಶರ್ಕರಾಂ ಖಾದಿತುಂ ಶಿಶುಃ ಮುಖಂ ಉದ್ಘಾಟಯತಿ ತದಾ ಔಷಧಂ ಸ್ಥಾಪಯತಿ. ತದ್ವತ್ ಶರ್ಕರಾರ್ಥಂ ಯಥಾ ಶಿಶುಃ ಮುಖಂ ಉದ್ಘಾಟಯತಿ ಕರ್ಮ ಕರೋತಿ. ಫಲಾರ್ಥಂ ಕರ್ಮ ಕುರ್ಮಃ. ಆದೌ ಫಲಾರ್ಥಂ ಕರ್ಮ ಕೃತ್ವಾ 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 ಯದಾ ಅಭ್ಯಾಸಃ ಭವತಿ ಅನಂತರಂ ಫಲತ್ಯಾಗೇನ ಕರ್ಮ ಕರ್ತುಂ ಶಕ್ನುಮಃ ಇತಿ ರೋಚನಾರ್ಥಂ ಫಲಶ್ರುತಿಃ. ತದಪಿ ಅಗ್ರೆ ಸ್ಪಷ್ಟತೆಯ ಉಕ್ತಮಸ್ತಿ. ಯಥಾ ಭೈಷಜ್ಯ ರೋಚನಂ ಇತ್ಯಪಿ ಭಾಗವತೆ ಇವ ಏತತ್ ಸರ್ವಂ ವಿದ್ಯತೆ. ತರ್ಹಿ ಭಾಗವತೆ ಸ್ಪಷ್ಟತೆಯ ನಿಷ್ಕಾಮಕರ್ಮಣಃ ನಿರೂಪಣಂ ಕೃತಮಸ್ತಿ. ಕಿಂ ತತ್ ನಿಷ್ಕಾಮಕರ್ಮ ಇತ್ಯುಕ್ತೆ ಫಲಕಾಮನಾಂ ವಿನಾ ಭಗವತ್ ಪ್ರೀತಿ ಸಂಪಾದನಾರ್ಥಮೇವ ಸರ್ವಂ ಕರ್ಮ ಕರ್ತವ್ಯಂ. ತತ್ಕರ್ಮ ಹರಿತೋಷಂ ಯತ್. ಕಥಂ ಕರ್ಮ ಕರ್ತವ್ಯಂ ತದಪಿ ಶ್ಲೋಕಂ ಸ್ಮರಂತು. ಶೃಣ್ವನ್ ಗೃಣನ್ ಸಂಸ್ಮರಯಂಶ್ಚ ಚಿಂತಯನ್ ನಾಮಾನಿ ರೂಪಾಣಿ ಚ ಮಂಗಲಾನಿ ತೇ ಕ್ರಿಯಾಸು ಯಸ್ತ್ವಚ್ಚರಣಾರವಿಂದಯೋಃ ಆವಿಷ್ಟಚಿತ್ತೋ ನ ಭವಾಯ ಕಲ್ಪತೆ. ಸ್ಪಷ್ಟತೆಯ ಉಕ್ತಮಸ್ತಿ. ಇತಃ ಪರಂ ಕಿಂ ಅಪೇಕ್ಷತೆ? ಶೃಣ್ವನ್ ಗೃಣನ್ ಕರ್ಮ ಕುರು. ಶ್ರವಣಂ ಸರ್ವಂ ಭಜನಂ ಸರ್ವಂ ಕರ್ತವ್ಯಂ. ಕರ್ಮ ಅವಶ್ಯಂ ಕರ್ತವ್ಯಂ. ಪರಂತು ತಸ್ಮಿನ್ ಸಂದರ್ಭೆ ಭವಾನ್ ವೈದ್ಯಃ ವಾ ವೈದ್ಯಕೀಯಂ ಕರೋತು, ಪ್ರಾಮಾಣಿಕರೀತ್ಯಾ ಕರೋತು, ಅಪ್ರಾಮಾಣಿಕತಾಂ ಮಾ ಪ್ರದರ್ಶಯತು. ತತ್ರ ಭಗವತ್ ಪ್ರೀತಿಃ ಭವತು. ಯೇ ರೋಗಿನಃ ಸಂತಿ ತೇಷಾಂ ರೋಗಹರಣೇನ ತತ್ರ ವಿದ್ಯಮಾನಃ ಭಗವಾನ್ ತೃಪ್ಯತು ಇತಿ ಕರ್ಮ ಕರೋತು. ಧನಂ ಸ್ವೀಕರೋತು, ಚಿಂತಾ ನಾಸ್ತಿ. ಯಾವದಾವಶ್ಯಕಂ ತಾವತ್ ಸ್ವೀಕರ್ತವ್ಯಂ. ಏವಂ ಅಧ್ಯಾಪಕಃ ಶಿಷ್ಯಾನ್ ಬೋಧಯತಿ, ವೈದ್ಯಃ ಚಿಕಿತ್ಸಾಂ ಕರೋತಿ, ಇಂಜಿನಿಯರ್ ಕನ್ಸ್ಟ್ರಕ್ಷನ್ ಕರೋತಿ. ಯತ್ ಕಿಮಪಿ ಕರ್ಮ ಕರೋತು ತತ್ರ ಪ್ರಾಮಾಣಿಕತಾ ಸ್ಯಾತ್, ತತ್ರ ಭಗವದ್ ಬುದ್ಧಿಃ ತತ್ರ ಸ್ಯಾತ್. ನಾಮ ಸರ್ವತ್ರಾಪಿ ಭಗವಾನ್ ವಸತಿ, ತಸ್ಯ ತೋಷಣಾರ್ಥಮೇವ ಮಮ ಕರ್ತವ್ಯಂ ಇದಂ ಇತಿ ಮತ್ವಾ ಯಃ ಕರ್ಮ ಕರೋತಿ ತತ್ ಭಗವತ್ ಪ್ರೀತಿಕರಂ ಭವತಿ. ಏತಾದೃಶಂ ಕರ್ಮ ಬೋಧಯತಿ ಭಗವದ್ಗೀತಾ. ಏವಂ ಪರಾಭಕ್ತಿಃ ಅಪೇಕ್ಷತೆ. ತದರ್ಥಮೇವ ಉಕ್ತಂ ಪತ್ರಂ ಪುಷ್ಪಂ ಫಲಂ ತೋಯಂ ಯೋ ಮೇ ಭಕ್ತ್ಯಾ ಪ್ರಯಚ್ಛತಿ ತದಹಂ ಭಕ್ತ್ಯುಪಹೃತಂ ಅಶ್ನಾಮಿ ಪ್ರಯತಾತ್ಮನಃ ಇತಿ ತತ್ರ ಭಗವದ್ಗೀತಾಯಾಮಸ್ತಿ. ತಸ್ಯೈವ ವಿವರಣಂ ಭವತಿ ಭಕ್ತಿಯೋಗೋ ಭಗವತಿ ತನ್ನಾಮಗ್ರಹಣಾದಿಭಿಃ ಇತಿ ಅಜಾಮಿಲ ಪ್ರಸಂಗೆ. ಯಮಭಟಾನ್ ವದತಿ, ಅರೇ ಪಶ್ಯತು ಭೋಃ, ಸಹ ಅಸಾಧಾರಣಃ ಅಸ್ತಿ. ಭಗವನ್ನಾಮ ಸಂಕೀರ್ತನಂ ಕೃತ್ವಾ ಸಹ ಉಪರಿ ಆಗತವಾನ್. ತಸ್ಯ ಗ್ರಹಣೇನ ಭವತಾಂ ಮಹತಿ ಹಾನಿಃ ಸ್ಯಾತ್, ತ್ಯಜತು ಇತಿ ವದತಿ. ತರ್ಹಿ ಏವಂ ಭಗವತಃ ನಾಮಸ್ಮರಣೇನ
कथम अजामिलः मुक्तः इत्युक्ते तस्य पृष्ठतः भक्तिरस्ति। अजामिलः अभक्तः नैव, अभक्तः आसीत् संसारे, परन्तु यदा पुत्रनामस्मरणं कृतवान् झटिति भगवती विशिष्टा भक्तिः आगता। यतोहि पूर्वजन्म संस्कारः, पूर्वस्मिन् जन्मनि विद्यमानः यः संस्कारः तस्य फलम् अधुना प्राप्तं तेन। अस्मिन् जन्मनि तेन अन्यायं कृतं तत्तु सत्यं, सः अयोग्यः आसीत् सत्यं, परन्तु नामस्मरणस्य कारणं तावत् तदेव इति भागवतेन वयं द्रष्टुं शक्नुमः। तदेव पत्रं पुष्पम्, अतः भगवतः कृते पत्रम् अर्पयामः, पुष्पाणि अर्पयामः, जलं दद्मः, मोक्षः भवतु इत्युक्ते नैव। भक्तिः, असाधारण भक्तिः अपेक्षते, भक्त्यैव तुष्टिमभ्येति। एवमेव 15 अध्याये भवन्तः जानन्ति किम् अन्तिमश्लोकः तत्र भवति। न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा। असङ्गशस्त्रं नाम किम्? असङ्गः नाम शस्त्रं भवति, तत् असङ्गः नाम सङ्ग डिटाच्मेण्ट् इत्यर्थः। तर्हि असङ्गशस्त्रं तत् शस्त्रं भवति। कथं शस्त्रं भवति इति अस्माकं मनसि सन्देहः जायते। तस्य उत्तरं दत्तं भागवते पुरूरवप्रसङ्गः, पुरूरवकथाप्रसङ्गः भवति। ज्ञानासिना उपासनया शितेन, ज्ञानासिना उपासनया शितेन, शितेन अत्यन्तं तीक्ष्णेन इत्यर्थः। तर्हि ज्ञानमेव असिः, असिः नाम खड्गः, ज्ञानमेव असिः भवति। तत् उपासनया शितं विद्यते, शितः विद्यते, अत्यन्तं तीक्ष्णः विद्यते। तर्हि असङ्गः, असङ्गरूप सङ्गत्यागेन किं कर्तव्यं? कर्म कर्तव्यं। फलकामनां विना कर्म कर्तव्यं। सङ्गः न स्यात्, तत्र अभिमानः न स्यात्। अभिमानं परित्यज्य यः कर्म करोति तेन कर्मणा वैराग्यं जायते। वैराग्येन को लाभः इत्युक्ते विशुद्धमनस्कः जायते। विशुद्धे मनसि ज्ञानम् उत्पद्यते, ज्ञानेन भक्तिः वर्धते। तादृशभक्तिविशिष्टेन ज्ञानेन तदे स एव खड्गः, तेन छेदनं कर्तुं वयं शक्नुमः। एतावान् अर्थः तत्र निहितः विद्यते इति भागवतदर्शनेन वयं कर्तुं ज्ञातुं शक्नुमः इति। एवम् अनेके विचाराः सन्ति। यद्यपि 11 उदाहरणानि स्वीकृत्य आगतानि, तथापि समयः नास्ति इति कृत्वा एतावान् अवकाशः, एतादृशः अवकाशः मह्यं प्रदत्तः इति कृत्वा अत्र ये संयोजकाः सन्ति, विशेषतः माधव गोपीनाथ दास महाभागाः, तेषां सर्वेषां कृतेपि धन्यवादान् वितीर्य विरमामि। नमो नमः। श्रीकृष्णाय।